माता मातृगणा प्रसन्न मनसा कुर्वन्तु ते मङ्गलम्। लोकेश कमलासन श्रुतिपति चन्द्रस्य तारापति स्कन्द सैन्यपतिर्गुरुसुरपति शम्भु पशूनां पति विष्णोर्यज्ञपतिर्हविर्हुतपति सूर्यग्रहाणां पति विख्याता विबुधा प्रसन्न हृदया कुर्वन्तु ते मङ्गलम्। दुर्गा दुर्गतिनाशिनी भयहरा कल्याण संसाधिनी पद्मा पद्मनिवासिनी भगवती सौभाग्य सम्पादिनी काली काल विमोहिनी शुभमयी वाणी यशोवर्धिनी प्रख्याता इह देविका प्रतिपदम् कुर्वन्तु ते मङ्गलम्। वाल्मीकिश्च सनातनश्च सनक कौश्च पुनः काश्यप जाबालिश्च पराशरश्च पुलह गर्गो वसिष्ठ भृगुः व्यास पञ्चशिख क्रतुश्च कपिल शक्ति तथा गौतमः सुख्याता मुनय प्रसन्न हृदया कुर्वन्तु ते मङ्गलम्। ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवा शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। यतो यतः सनिहसे ततो न अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः सुशान्तिर्भवतु। ॐ अग्निमीळे पुरोहितं यज्ञस्य देवनुक्तिदं होतारं रत्नधातमम्। ॐ इषिते वायवस्तदेववः सविता प्रापयतु श्रेष्ठतमाय कर्मण आप्यायुधमग्न्या इन्द्राय भागं प्रजावतिरनविवाहजग्मामावस्तेन ईशतमाघसंसो ध्रुवा अस्मिनि गोपत्तौ स्यात् ब्रह्म जजमानस्य पशून् पाहि। ॐ आयाहि वीतये गृणान हव्यदातये निहता सत्सुर्वहर्षि। ॐ सन्नदेवीरभिष्टय आपो भवन्तु वीतये संजोरभि स्रवन्तु नः। ॐ ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं। खल्लुदं ब्रह्मासि त्वं साक्षात् दात्मसि नित्यं श्रुतं वस्मि सत्यं वस्मि अव त्वं माम् अववक्तारम् अवश्रुतारम् अवदातारम् अवधातारम् अवानुसामनशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवसुतरातात् अवदक्षिणातात् अवचोधातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममय त्वं सचिदानन्ददिव्योऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमय विज्ञानमयसि सर्वं जगदिदं तत्त्वजायते सर्वजगदिदं तत्त्वतिष्ठति सर्वजगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा त्वं ब्रह्म भूर्भुवः स्वः ॐ गणादिपूर्वमुसाज्य वर्णादि तदनन्तरम् अनुस्वार परतरः अर्धेन्दोरस्थितं सारेण रुद्धम् एव तव मनुष्यरूपम् गकारपूर्वरूपम् अकारमध्यमरूपम् अनुस्वारस्यान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानं संहिता सन्धि सैषा गणेशविद्या गणदर्शिः निवृत गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाश अङ्कुशधारिणम् अभयं वरदं हस्ते बिभ्राणं शकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्याद्यौ प्रकृते पुरुषात् परम् एवं ध्यायति तु नित्यं स योगी योगिनां वरः। नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। एतदथर्वशीर्षं ज्योतिते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वतमुखमेधते सः पञ्च महापापात् प्रमोच्यते सायमधियान दिवसकृतं पापं नाशयति प्रातरधियान रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानः अपापो भवति सर्वताधियनाः अविघ्न भवति धर्मार्थकाममोक्षमुत्सविन्दति। इदमथर्वशीर्ष्यं शिष्याय न देयं जो यदिः महानास्यति स पापीयान् भवति सहर्षावर्तनाद्यं काममधिपेतं तमन्येन साधयते अनेक गणपतिरभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनस्मञ्जतिः स विद्यावान् भवति इति अथर्ववाक्यं ब्रह्माद्याचरणविद्यात् न बिभेति कदाचिनेति जो दुर्गाङ्कुरे यजति स वैश्रवणपमो भवति जो लाजर्जति सः यशोवान् भवति स मेधावान् भवति जो मोदकसहस्रेण यजति स वाञ्छित फल प्राप्नोति यः साज्य समिद्भ्यो यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्या प्रतिमांसनिधौ वा जपत्वा सिद्धमन्त्र भवति महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते स सर्वविद् भवति। स सर्वविद् भवति य एवं वेदः इत्युपनिषदम्। ॐ सर्वेषां स्वस्तिर्भवतु, सर्वेषां शान्तिर्भवतु, सर्वेषां पूर्णं भवतु, सर्वेषां मङ्गलं भवतु। ॐ भूर्भुवः स्वः। ॐ विष्णुर्गङ्गाद्या सरितत्रागच्छत गङ्गैश्वरमुनैश्चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। कुरुक्षेत्रे गया गङ्गा प्रभास पुष्कराणि च एतानि पुण्यतीर्थानि पूजाकाले भवन्त्यः। गङ्गा यमुना सरस्वती नर्मदा कृष्णा कावेरी भीमरथी भागीरथी तुङ्गभद्रा। ॐ प्रभास प्रयाग तीर्थेभ्यो नमो नमः। ॐ ब्राह्मणी वैतरणी ऋषिकुल्या बुढाबलंग सुवर्णरेखा खरस्रोताः प्राची पायिका महानदी चित्रोत्पलाः प्रभास प्रयाग पुष्कर गोमती तीर्थेभ्यो नमो नमः। रोहिणी मार्कण्डेय इन्द्रचन्द्र बिन्दुसागर नरेन्द्र श्वेतगंगा सर्वेभ्यो पुण्यतीर्थेभ्यो नमो नमः। सप्तसागर महोदधि तीर्थेभ्यो नमो नमः। चन्द्रभागा तीर्थेभ्यो नमो नमः। उत्कल प्रदेश सर्वेभ्यो तीर्थेभ्यो नमो नमः। पूजाकाले भवन्त्यः पुष्पाञ्जलि। ॐ देवी सुरेश्वरी भगवती गङ्गे त्रिभुवन तारिणी सरल तरङ्गे शङ्कर मौळि विहारिणी विमले मम मतिरास्तां तव पद कमले। ॐ गङ्गादेवी नमो नमः। गङ्गाद्या सर्वेभ्यो पुण्यतीर्थेभ्यो नमो नमः। बद्रीनाथ केदारनाथ रामनाथ द्वारिकानाथ जगन्नाथ द्वादश ज्योतिर्लिंगेभ्यो नमो नमः। सर्वेभ्यो पुण्यतीर्थेभ्यो नमो नमः। जल संस्कार।